ओम अथ श्री कृष्ण अष्टोत्तर शतनाम स्तोत्रम्। ओम श्री कृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुष विग्रहः श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदा शङ्खाम्बुजायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुना वेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानंद विग्रहः नवनीत नवाहारी मुचुकुंद प्रसादकः षोडशस्त्री सहस्रे शक्ति भंगो मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृत तृणावर्तो यमलार्जुन भञ्जनः उत्तालताल भेत्ता च तमाल श्यामलाकृतिः गोप गोपीश्वरो योगी सूर्यकोटि समप्रभः लीलापतिः परम ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरंजनः कामजनकः कंजलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृंदावनांत संचारी तुलसीदाम भूषणः मन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर महायुद्ध विशारदः संसार वैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपाल शिरच्छेत्ता दुर्योधन कुलान्तकृत विरुदाक्रूर वरदो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसंकल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्म मुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्य विशारदः वृषभासुर विध्वंसी बकारिर्बाणबाहुकृत् युधिष्ठिर प्रतिष्ठाता बहिर्बहवावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहो दधिः कालीय फणिमाणिक्य रंजित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशनः नारायणः परब्रह्म पन्नगाशनवाहनः जलक्रीडा समासक्त गोपीवस्त्रापहारकः अन्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्पर कृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुष विग्रहः श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदा शङ्खाम्बुजायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुना वेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी
सच्चिदानंद विग्रहः नवनीत नवाहारी मुचुकुंद प्रसादकः षोडशस्त्री सहस्रे शक्ति भंगो मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो गोविन्दाम्पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृत तृणावर्तो यमलार्जुन भञ्जनः उत्तालताल भेत्ता च तमाल श्यामलाकृतिः गोप गोपीश्वरो योगी सूर्यकोटि समप्रभः इलापतिः परम ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्त संचारी तुलसीदाम भूषणः मन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर महायुद्ध विशारदः संसार वैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसन कर्षकः शिशुपाल शिरच्छेत्ता दुर्योधन कुलान्तकृत विरुदाक्रूर वरदो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसंकल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्म मुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्य विशारदः वृषभासुर विध्वंसी बकारिर्बाणबाहुकृत् युधिष्ठिर प्रतिष्ठाता बहिर्बहवावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहो दधिः कालीय फणिमाणिक्य रंजित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशनः नारायणः परब्रह्म पन्नगाशनवाहनः जलक्रीडा समासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्पर कृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदा शङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्द विग्रहः नवनीत नवाहारी मुचुकुंद प्रसादकः षोडशस्त्री सहस्रे शक्ति भंगो मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो गोविन्दाम्पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृत तृणावर्तो यमलार्जुन भञ्जनः उत्तालताल भेत्ता च तमाल श्यामलाकृतिः गोप गोपीश्वरो योगी सूर्यकोटि समप्रभः इलापतिः परम ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः
गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्त संचारी तुलसीदाम भूषणः मन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विरुदाक्रूर वरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत् युधिष्ठिरप्रतिष्ठाता बहिर्बहवावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः अन्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्पर कृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदा शङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रे शक्तिभङ्गो मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो गोविन्दाम्पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृत तृणावर्तो यमलार्जुन भञ्जनः उत्तालताल भेत्ता च तमाल श्यामलाकृतिः गोप गोपीश्वरो योगी सूर्यकोटि समप्रभः इलापतिः परम ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्त संचारी तुलसीदाम भूषणः मन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः
वरदो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत् युधिष्ठिरप्रतिष्ठाता बहिर्बहवावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहो दधिः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्पर कृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रे शक्तिभङ्गो मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो गोविन्दाम्पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामजनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः मन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूरमहायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विरुदाक्रूर वरदो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत् युधिष्ठिरप्रतिष्ठाता बहिर्बहवावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहो दधिः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त
गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्पर।